चात्मवान् सुरेशशरणं शर्मा विश्वनेता प्रजा भवः असंवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरसिद्धसिद्धिसर्वाधिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा संवितः समः अमोघम् पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्रवाः अमृतशाश्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्योश्चतुर्दंशश्चतुर्भुजः राजेश्वरभोजनम् भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशो रमोघ शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगे वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो श्रीमान्नमे आत्मा महादिमृग महेश्वासो महे भर्ता श्रीनिवास सताङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृतः सर्वदृक्सिंह सन्धाता सन्निवासिरः अजोदुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषश्रग्वी वाचस्पतिरुदारधेः अग्रणिर्धामणिः श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाः आवर्धनो निवृत्तात्मा संवृतः संप्रवर्धनः असंवर्धको मन्येरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदुम् विश्वभोग्यभुः सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टप्रच्युतिः सिद्धार्थसिद्धसङ्कल्पसिद्धिरसिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्ने महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजोजुजिदरप्रकाशात्मा प्रतापनः वृद्धस्रष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्युतिः अमृतांशुर्भवो भानुशशबिन्दुस्वरेश्वरः औषधम् जगदस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नरः कामः कामकृत्कान्तः कामकामप्रदप्रभुः युगादिवद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुगनन्तयुत इष्टो विशिष्टशिष्टेश्च शिखण्डे नभुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महेधरः अच्युतप्रतिदप्राणप्राणदो वासवाद्विजः अपान्विधिरनिष्ठानमप्रमत्तप्रतिष्ठितः सन्दःसन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो रादिदेव पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्गणेश्वरः अनुकूलशतावर्तपर्णीवर्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरवृत महर्धिरुद्धोरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवार्षमितिन्ययः निक्षरो रोहितो मार्गो हेतुर्नामोदरः सः महीधरो महाभागो वेगवानमिताशनः
उद्भवक्षोभणो देवश्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धे परमस्पष्टस्तुष्टपुष्टसुवेक्षणः रामो विरामो विरजो मार्गो देयो नयो नयः वीरशक्तिमतांशेषो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुहृदोक्षयः ऋतुसुदर्शनकालपरमेष्ठीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रवाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णश्च विष्णो भूर्धर्मयोगो महामकः नक्षत्रनिर्नक्षत्रे क्षमक्षामः समीहनः यज्ञैज्यो महेजश्च क्रतुसत्रंसतां गतिः सर्वदर्शी भूत्वात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापणस्ववशो व्यापे नैकात्मा नैककर्मकृतः वत्सलो वत्सलो वत्से रत्नगर्भो धरेश्वरः धर्मबुद्धर्मकृद्धर्मे सदसक्षरमक्षरम् अविज्ञातः सहस्रांशुर्विधाता कृतलक्षणः प्रवस्तिने विसत्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतवृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतमः सोम पुरुषत्तमः विनयो जय सत्यसन्धो दाशारः सात्वदाम्पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिर्नन्ता त्वा महोदधिशयोन्नकः अजो महारस्वाभाव्यो निता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीसाध्यक्षो महाशङ्खकृतान्तकृत महाबराहो गोविन्द सुसेन कनकाङ्गदे गुह्योगभियोगनो मुक्तशङ्करकलाधरः मेधाशाङ्गो हितकृष्णो दृढः सङ्कर्षणोचितः वरुणो वारुणो वृक्ष पुष्कराशो महामनाः भगवान् भगहानन्दे वनमालीहरायः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुधारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः निशामा सामगः सामा निर्वाणम् भेषजम् विषम सन्न्यासकृच्छमः शान्तो निष्ठाशान्तिपरायणः शुभाङ्गशान्तिरस्रष्टा कुमुदकुमलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीनिवावनः श्रीधर श्रीकरश्रेय श्रीमान्यो कर्त्रयाश्रयः स्वक्षसङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्यर्तिर्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरणीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मादर्चदकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो गतिरथ प्रद्युम्नो हितविक्रमः कालने मिलिहावीर शौरेशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामेकान्तकृतागमः अनिर्देश्य पूर्वेश्वरवीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः
महाक्रतुर्महायज्वा महायज्ञो महाहवे सव्यस्तव प्रियस्तोत्रम् सुधिस्तोतारणप्रियः पूर्णपूरयता पुण्यपुण्यगिर्दीर्णामयः मनोजवस्यतरो वसुनेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गते सत्कृते सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासश्रियामुनः भूतावासो वासुदेवः सर्वासुनिरयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्वित्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतानः एकोनैकसवक्त किं यत्तत्पतनमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमशून्यो धृताशीलश्चलश्चरः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृ सुमेधामेधयो धन्य सत्यमेधाधराधरः तेजोरुषो द्विपितरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्धिश्चतुर्बाहोश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपान् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः सुताङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्लोचनः अर्को वाजसनः शृङ्गे जयन्तः सर्वविद्यये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाधदो महाकर्तो महाभूतो महानिधिः कुमदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशोऽमृतोपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिश्चत्रुतापनः न्यग्रोधो दुम्बरोश्वस्तश्चानूराग्रशोधनः सहस्राति सप्तजिह्वः सप्तयधा सप्तवाहनः अमूर्तिर्हनोचिन्यो भयकृद्भयनाशनः अनुर्बृहकृशस्तूरो गृणभृण्निर्गुणो महान् अकृतस्वकृतस्वास्य प्रापुंशो वंशवर्धनः भारवृत्तदितो योगी योगेश सर्वकामदः आश्रमश्रमलक्षामसुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो धन्यो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाघोरप्रियपृथ्वीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुद्भोक्ता सुमदो नैकजोग्रजः अनिर्विण्णः सदा महर्षे लोकाधिष्ठानमद्भुतः सनातनतमकपिलकतिरक्षयः स्वस्ति नः स्वस्ति भृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौधकुण्डले चक्रे विक्रम्युर्निदशासनः शब्दादिकः शब्दसः शिशिरश्चर्वरीकरः अक्रोरप्येषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्वयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारयोधाता पुष्पः सप्रजागरः उर्ध्वगसत्पदाचारप्राणरप्रणवप्रणः प्रमाणम् प्राणनिलयप्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्मवृत्तिजराजितः ऊर्ववस्वस्तरुस्तारः समिता प्रमितामः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः
यज्ञभृद्यज्ञभृद्यज्ञीयज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादरेव च आत्मयोनि स्वयम् जातो वैकारः सामगायनः देवकीनन्दनः स्रष्टा यदेश पापनाशनः शङ्खभृङ्गन्दके चक्रे शारङ्गन्वाकदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधो श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम रघुपति राघव राजा राम रघुपति राघव राजा राम पतित पावन सीताराम राजा राम सीताराम राजा राम सीताराम श्रीराम जय राम जय जय श्री राम जय राम जय जय राम श्री राम जय राम जय जय राम
का सबूरी हमको दिया है जीवन मंत्र का नाम किरडी सजाते नाग तीर पाय चढ़ती अपाय सर्व क्या।